अथ 48 सर्गः। ततस्तु रक्षोऽधिपतिर्महात्मा हनूमताक्षे निहते कुमारे मनः समाधाय तदेन्द्रकल्पं समादिदेशेन्द्रजितं सरोषात् त्वमस्त्रविच्छस्त्रविदां वरिष्ठः सुरासुराणामपि शोकदाता सुरेषु सेन्द्रेषु च दृष्टकर्मा पितामहाराधनसञ्चितास्त्रः तवास्त्रबलमासाद्य नासुरानमरुद्गणाः न चेकुः समरे स्थातुं सुरेश्वरसमाश्रिताः न कश्चित्त्रिषु लोकेषु संयुगे न गतश्रमः भुजवीर्याभिगुप्तश्च तपसा चाभिरक्षितः देशकालविभागज्ञस्त्वमेव मतिसत्तमः न तेऽस्त्यशक्यं समरेषु कर्मणा न तेऽस्त्यकार्यं मतिपूर्वमन्त्रणे न सोऽस्ति कश्चित् त्रिषु सङ्ग्रहेषु वै न वेदयस्तेऽस्त्रबलं बलं च ते ममानुरूपं तपसो बलं च ते पराक्रमश्चास्त्रबलं च संयुगे न त्वां समासाद्य रणावमर्दे मनश्रमं गच्छति निश्चितार्थम् निहताः किङ्कराः सर्वे जम्बुमाली च राक्षसः अमात्यपुत्रा वीराश्च पञ्चसेनाग्रयाजिनः बलानि सुसमृद्धानि साश्वनागरथानि च सहोदरस्ते दयितः कुमारोक्षश्च सूदितः न हि तेष्वेव मे सारो यस्त्वय्यरिनिषूदन इदं हि दृष्ट्वा मतिमन्महद्बलं कपेः प्रभावं च पराक्रमं च त्वमात्मनश्चापि समीक्ष्य सारं कुरुष्व वेगं स्वबलानुरूपम् बलावमर्दस्त्वयि सन्निकृष्टे यथा गतेषां यतिशान्तशत्रौ तथा समीक्ष्यात्मबलं परं च समारभस्वास्त्रविदां वरिष्ठ न वीरसेना गणशोच्यवन्ति न वज्रमादाय विशालसारम् न मारुतस्यास्य गतिप्रमाणं न चाग्निकल्पः करणेन हन्तुम् तमेवमर्थं प्रसमीक्ष्य सम्यक् स्वकर्मसां याद्धि समाहितात्मा स्मरंश्च दिव्यं धनुषोऽस्त्रवीर्यं व्रजाक्षतं कर्म समारभस्व न खल्वियं मतिश्रेष्ठा यत्त्वां सम्प्रेषयाम्यहम् इयं च राजधर्माणां क्षत्रस्य च मतिर्मता नानाशस्त्रैश्च सङ्ग्रामे वैशारद्यमरिन्दम अवश्यमेव बोद्धव्यं काम्यश्च विजयोरणे ततः पितुस्तद्वचनं निशम्य प्रदक्षिणं दक्षसुतप्रभावः चकार भर्तारमहीनसत्त्वो रणाय वीरः प्रतिपन्नबुद्धिः ततस्तैः स्वगणैरिष्टैरिन्द्रजित् प्रतिपूजितः युद्धोद्धतः कृतोत्साहः सङ्ग्रामं प्रत्यपद्यत श्रीमान् पद्मपलाशाक्षो राक्षसाधिपतेः सुतः निर्जगाम महातेजाः समुद्र इव पर्वसु सपक्षिराजा निलतुल्यवेगैर्व्यालैश्चतुर्भिः सिततीक्ष्णदंष्ट्रैः रथं समायुक्तमसङ्गवेगं समारुरोहेन्द्रजिदिन्द्रकल्पः सरथी धन्विनां श्रेष्ठः शस्त्रज्ञोऽस्त्रविदाम्बरः रथेनाभिययौ क्षिप्रं हनूमान् यत्र सोऽभवत् स तस्य रथनिर्घोषं ज्यास्वनं कार्मुकस्य च निशम्य हरिवीरोऽसौ सम्प्रहृष्टतरोऽभवत् सुवहच्चापमादाय शितशल्यांश्च सायकान् हनुमन्तमभिप्रेत्य जगामरणपण्डितः तस्मिंस्ततः संयति जातहर्षे रणाय निर्गच्छति बाणपाणौ दिशश्च सर्वाः कलुषा बभूवुर्मृगाश्च रौद्रा बहुधा विनेदुः समागतास्तत्र तु नागयक्षा महर्षयश्चक्रचराश्च सिद्धाः नभः समावृत्य च पक्षिसङ्घा विनेदुरुच्चैः परमप्रहृष्टाः आयान्तं सरथं दृष्ट्वा तूर्णमिन्द्रजितं कपिः विननादमहानादं यवर्धत च वेगवान् इन्द्रजित्तुरथं दिव्यमास्थितश्चित्रकार्मुकः धनुर्विस्फारयामास तटिदूर्जितनिस्वनम् ततः समेतावतितीक्ष्णवेगौ महाबलौ तौ रणनिर्विशङ्कौ
कपिश्च रक्षोऽधिपतेश्च पुनः सुरासुरेन्द्राविव बद्धवैरौ सतस्य वीरस्य महारथस्य धनुष्पतः संयति सम्मतस्य शरप्रवेगम् व्यहनत्प्रवृद्धश्च चारमार्गे पितुरप्रमेयः ततः शराणायत तीक्ष्णशल्यान् सुपुत्रिणः काञ्चन चित्रपुङ्खान् मुमोच वीरः परवीरहन्ता सुसन्नतान् वज्रनिपातवेगान् सतस्य तुस्यन्दननिस्वनम् च मृदङ्गभेरी पटहस्वनम् च विकृष्यमाणस्य च कार्मुकस्य निशम्य घोषम् पुनरुत्पपात शरणामन्तरेष्वाशु व्यवर्तत महाकपिः हरिरस्याभिलक्ष्यस्य मोहयल्लक्ष्यसङ्ग्रहम् शराणामग्रतस्तस्य पुनः समभिवर्तत प्रसार्य हस्तौ हनुमानुत्पपातानिलात्मजः तावुभौ वेगसम्पन्नौ रणकर्मविशारदौ सर्वभूतमनोग्राहि चक्रतुर्युद्धमुत्तमम् हनूमतो वेदनराक्षसोऽन्तरम् न मारुतिस्तस्य महात्मनोऽन्तरम् परस्परम् निर्विशहौ बभूवतुः समेत्यतौ देवसमानविक्रमौ ततस्तु लक्ष्ये सविहन्यमाने शरेष्वमोघेषु च सम्पतत्सु जगामचिन्ताम् महतीम् महात्मा समाधिसंयोगसमाहितात्मा ततो मतिम् राक्षसराजसूनुश्चकार तस्मिन् हरिवीरमुख्ये अवध्यताम् तस्य कपेः समीक्ष्य कथम् निगच्छेदिति निग्रहार्थम् ततः पैतामहम् वीरः सोऽस्त्रमस्त्रमिदम्बरः सन्दधे सुमहातेजास्तम् हरिप्रवरम् प्रति अवध्योऽयमिति ज्ञात्वा तमस्त्रेणास्त्रतत्त्वविद् निजग्राह महाबाहुर्मारुतात्मजमिन्द्रजित् तेन बद्धस्ततोऽस्त्रेण राक्षसेन स वानरः अभवन्निर्विचेष्टश्च पपात च महीतले ततोऽथ बुद्ध्वा स तदस्त्रबन्धम् प्रभोः प्रभावाद्विगतात्मवेगः पितामहानुग्रहमात्मनश्च विचिन्तयामास हरिप्रवीरः ततः स्वायम्भुवैर्मन्त्रैर्ब्रह्मास्त्रमभिमन्त्रितम् हनूमांश्चिन्तयामास वरदानम् पितामहात् न मेऽस्य बन्धस्य च शक्तिरस्ति विमोक्षणे लोकगुरोः प्रभावात् इत्येव मत्वा विहितोऽस्त्रबन्धो मयात्मयोनेरनुवर्तितव्यः सवीर्यमस्त्रस्य कपिर्विचार्य पितामहानुग्रहमात्मनश्च विमोक्षशक्तिम् परिचिन्तयित्वा पितामहाज्ञामनुवर्तते स्म अस्त्रेणापि हि बद्धस्य भयम् मम न जायते पितामहमहेन्द्राभ्याम् रक्षितस्यानिलेन च ग्रहणे वापि रक्षोभिर्महान् मे गुणदर्शनः राक्षसेन्द्रेण संवादस्तस्माद् गृह्णन्तु माम् परे स निश्चितार्थः परवीरहन्ता समीक्ष्यकारी विनिवृत्तचेष्टः परैः प्रसह्याभिगतैर्निगृह्य ननादतैस्तैः परिभर्त्स्यमानः ततस्तम् राक्षसा दृष्ट्वा निर्विचेष्टमरिन्दमम् बबन्धुशनवल्कैश्च द्रुमचीरैश्च संहतैः सरोचयामास परैश्च बन्धनम् प्रसह्य वीरैरभिनिग्रहम् च कौतूहलान् माम् यदि राक्षसेन्द्रो द्रष्टुम् व्यवस्येदिति निश्चितार्थः सबद्धस्तेन वल्केन विमुक्तोऽस्त्रेण वीर्यवान् अस्त्रबन्धः स चान्यम् हि न बन्धमनुवर्तते अथेन्द्रजित्तु द्रुमचीरबद्धम् विचार्य वीरः कपिसत्तमम् तम् विमुक्तमस्त्रेण जगामचिन्ताम् नान्येन बद्धो ह्यनुवर्ततेऽस्त्रम् अहो महत्कर्म कृतम् निरर्थकम् न राक्षसैर्मन्त्रगतिर्विमृष्टा पुनश्च नास्त्रे विहतेऽस्त्रमन्यत् प्रवर्तते संशयिता स्म सर्वे अस्त्रेण हनुमान् मुक्तो नात्मानमवबुध्यत कृष्यमाणस्तु रक्षोभिस्तैश्च बन्धैर्निपीडितः हन्यमानस्ततः क्रूरैराक्षसैः काष्ठमुष्टिभिः समीपम् राक्षसेन्द्रस्य प्राकृष्यत स वानरः
अथेन्द्रजित्तं प्रसमीक्ष्य मुक्तम् अस्त्रेण बद्धं द्रुमचीरसूत्रैः व्यदर्शयत्तत्र महाबलं तं हरिप्रवीरं सगणाय राज्ञे तं मत्तमिव मातङ्गं बद्धं कपिवरोत्तमम् राक्षसा राक्षसेन्द्राय रावणाय न्यवेदयन् कोऽयं कस्य कुतो किं कार्यं को व्यपाश्रयः इति राक्षसवीराणां तत्र संजज्ञिरे कथाः हन्यतां दह्यतां वापि भक्ष्यतामिति चापरे राक्षसास्तत्र संक्रुद्धाः परस्परमथाब्रुवन् अतीत्यमार्गं सहसा महात्मा स तत्र रक्षोऽधिपपादमूले ददर्श राज्ञः परिचारवृद्धान् गृहं महारत्नविभूषितं च स ददर्श महातेजा रावणः कपिसत्तमम् रक्षोभिर्विकृताकारैः कृष्यमाणमितस्ततः राक्षसाधिपतिं चापि ददर्श कपिसत्तमः तेजोबलसमायुक्तं तपन्तमिव भास्करम् सरोषसंवर्तितताम्रदृष्टिर्दशाननस्तं कपिमन्ववेक्ष्य अथोपविष्टान् कुलशीलवृद्धान् समादिशत्तं प्रतिमन्त्रिमुख्यान् यथाक्रमं तैः स कपिर्विपृष्टः कार्यार्थमर्थस्य च मूलमादौ निवेदयामास हरीश्वरस्य दूतः सकाशादहमागतोऽस्मि। ॐ इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे इन्द्रजिदभियोगो नाम 48 सर्गः। ॐ